श्रीमते रामानुजाय नमः। श्रीमते निगमान्त महादेशिकाय नमः। श्री पादुका सहस्रम् अभिषेक पद्धतिः सप्तमी। पाहि न पादुके यस्याः विदास्यन्नभिषेचनम् आभिषेचनिकं भाण्डम् चक्रे राम प्रदक्षिणम्। पाहि न पादुके यस्याः विदास्यन्नभिषेचनम् आभिषेचनिकं भाण्डम् चक्रे राम प्रदक्षिणम्। राघवस्य चरणौ पदावनि प्रेक्षितुं त्वदभिषेकमीशतुः आभिषेचनिकभाण्डसन्निधौ यत्प्रदक्षिणगतिशनैर्ययौ मूर्धाभिषिक्तैर्नियमेन वाह्यौ विचिन्त्य नूनं रघुनाथपादौ रत्नासनस्तां मणिपादुके त्वां रामानुजन्मा वरदोऽभ्यषिञ्जत्। भ्रातुर्नियोगेऽप्यनिवर्तमानं राजाभिषेकं च परित्यजन्तम् रामानुजौ तौ ननु पारतन्त्र्यात् उभाभ्यां भवती जगाय निवेश रङ्गेश्वर पादरक्ष भद्रासने सादरमभ्यषिञ्चत्। वशी वसिष्ठो मनुवंशजानां महीक्षितां वंशपुरोहितस्त्वां कृताभिषेका भवती यतावद् रङ्गेश पादावनिरत्नपीठे गङ्गानिपातस् नपितां सुमेरोः अदित्यका भूमिम् अधश्चकार वसिष्ठमुख्यैर्विहिताभिषेका राज्यासने रामनिवेशयोग्ये तुष्टावरङ्गेश्वर पादरक्षे राचेतसस्त्वां प्रथमः कवीनां रक्षोवदार्थं मणिपादरक्षे रामात्मनो रङ्गपते प्रवासे रक्षोपकारात् भवती वितेने राजन्मतीं कोसलराजधानीं प्राप्ताभिषेका मणिपादरक्षे प्रतापमुग्रं प्रतिपद्यमाना शशास पृथ्वीं भवती यतावत् साकेत सिंहासन सार्वभौमी दशाननादीन् मणिपादरक्षे जिगीषतो दाशरथेर्वियोगात् जातोपतापा त्वयि सम्प्रयुक्तैः तीर्थोदकैरुच्चवसिता धरित्री अध्यासितं मनुमुखै क्रमशो नरेन्द्रैः आरोप्य देवि भवतीं तपनीयपीठं राज्याभिषेकमनगं मणिपादरक्षे रामोचितं तव वशं भरतो वितेने स्नेहेन देवि भवतीं विषयेऽपि सिञ्चन् द्विसप्तसङ्ख्यभुवनोदरदीपरेखां जातं रघुत्वः दिवाकर विप्रयोगात् अन्धं तमिस्रमहरत् भरतः प्रजानाम् हस्तापचेय पुरुषार्थफलप्रसूते मूलं पदावनि मुकुन्द महीरुहस्त्वम् छायाविशेषमदिशत् यदसौ प्रजानाम् आवर्जितैस्त्वयि शुभैरभिषेकतो यैः आह्नाय रामविरहात् परिखिन्नवृत्तेः आश्वासनाय भवति मणिपादरक्षे तीर्थाभिषेकमपदिश्य वसुन्धरायाः चक्रे तदा समुचितं शिशिरोपचारम् मालिन्यमाश्रितवती मणिपादरक्षे पङ्केन केकयसुता कलहोतितेन शुद्धिं पराम् अधिजगाम वसुन्धरेयं त्वत्तक्षणान् निपतितैरभिषेकतो यैः आवर्जितं मुनिगणेन जगद्विभूत्यै तोयं पदावनि तदा त्वयि मन्त्रपूतम् मूलावसेकसलिलं निगमद्रुमाणां शापोदगं च समभूषणदाचराणां विप्रोषिते रघुपतौ भवती यतार्हं मान्ये पदे स्थितिमति मनुवंशजानाम् आत्मन् यतर्वनिपुणैः प्रहितैः प्रजानाम् अश्रूण्यपास्यत् अभिषेकजलप्रवादैः प्रायो विशोषित
रसापति विप्रयोगात् पर्याकुलीकृत समुद्रपयोदरा गौही अम्बत्वदीयम् अभिषेकपय पिबन्ति धेनुर्बभूव जगतां धनधान्यदोग्ध्री वृत्ते यदावदभिषेकविधौ बभासे पश्चात्तवाम्बभरतेन धृतकिरीटः आकस्मिकस्वकुल विप्लव शान्तिहर्षात् प्राप्तस्त्विषाम् इव पतिर्मणिपादुके त्वाम् मनुवंशपुरोहितेन मन्त्रैः अभिमन्त्र्य त्वयि पादुके प्रयुक्तम् अभिषेकजलं शनेन राज्ञा शमयामास समुद्दितान् प्रतापान् पादपात् उपकृता रघुत्वहात् आलवालमिव पीठमाश्रिता अभ्यशेचि भवती तपोधनैः पारिजातलतिकेव पादुके अलगुभिर्अभिषेक व्यापृतैरम्बुभिस्ते दिनकरकुलदैन्यं पादुके शालयिष्यन् सकलु कमलयोने सूनुरादत्तमन्त्रेषु अधिकनियमयोगं शक्तिमातर्वनेषु दिनकरकुलजानां देवि पृथिवीपतीनां निरुपदिमधिकारं प्राप्नुवत्यां भवत्याम् अजनिषतसमस्ता पादुके तावकीन स्नपनसलिलयोगान् निम्नगास्तुङ्गभद्राः तव विधिवदुपात्ते सार्वभौमाभिषेके वरदसमयविद्भिः पादुके मन्त्रिमुख्यैः त्वदवधि निजकर्मस्थायिनीनां प्रजानां प्रथमयुगविशेषा प्रादुरासन् विचित्राः अवसित रिपुशब्दा नन्वभूस्त्वं तदानीं रघुपतिपदरक्षे लब्धराज्याभिषेका चलितभुजलतानां चामरग्राहिणीनां मणिवलयनिनादैर्मेधुरान् मन्त्रघोषान् समुचितमभिषेकं पादुके प्राप्नुवत्यां त्वयि विनिपतितानां देवि तीर्थोदकानां ध्वनिरनुगतमन्त्र सीदतां कोसलानां शमयितुमलमासीत् सङ्कुलानार्तनादान् विविशत् अनुविधेयं देवि राज्याभिषेकं परत इव यदि त्वं पादुके नान्वमस्ताः कथमिव रघुवीर कल्पयेत् अल्पयत्नः त्रिचतुर शरपातैस्तादृशं देवकार्यम् कतिचन पदपद्मस्पर्शसौख्यं त्यजन्ति व्रतम् अतुलम् अथास्त्वं वत्सरान् सावधाना रघुपतिपदरक्षे राक्षसैस्त्रासितानां रणरणकविमुक्तं येन राज्यं सुराणाम् अथर्वोपज्ञं ते विधिवत् अभिषेकं विदधताम् वसिष्ठाधीनाम् अपि उपचित चमत्कार बरया ज्वदास्तान्या रङ्गक्षितिरमन पादावनि तदा लगीयस्यो जाता रघुपरिषत् आहो पुरुषिकाः अभिषेचयतु स रामः पदेन वा स्पृशतु पादुके भवतीम् अविशेषितमहिमा त्वम् विशेष क्षमा समेतानाम् अभिषेचयतु स रामः पदेन वा स्पृशतु पादुके भवतीम् अविशेषितमहिमा त्वम् विशेष समासमेतानाम् इति श्री पादुका सहस्रे अभिषेक पद्धतिः सप्तमी।